कात्यायनाय या विद्महे कन्याकुमारीधीमहे तन्नो दुर्गैः प्रसोदयातु वैकृतिकं रगश्यं ऋष्युवाच देवी सात्विकी याद्वयोतिता सा चर्वा चण्डिका दुर्गा भद्रा भगवदीर्यते योगनित्रा हरेरुक्ता महाकालीदमोगुणा मधुकैटपनाचार्तं यां दुष्टवाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशलोचनामालया स्फुरद्दशनदंश्रासा भीमरूपापि भूमिप रूपसौभाग्यगान्धिनां सा प्रतिष्ठा महाश्रियः कट्कपानकदाशूलचक्रशङ्खपुसुण्डिभृतो परिकं कार्मुकं शीर्षं निष्योदत्रितितरं ततो एषा सा वैष्णवी माया महाकाली तुरत्यया गुर्यात् पूजाकर्तुश्चराचरं सर्वदेवचरीरेभ्यो याविर्भूतामिदप्रभा त्रिगुणा सा महालक्ष्मी साक्षाण्महिषमर्दिने श्वेताननानीलभुजा सुस्वेदस्तनमण्डला रक्तमत्या रक्तपादा नीलजङ्गोरुन्मता सुचित्रजघना चित्र माल्यां परविभूषण चित्रानुलेपनागान्तिरूपसौभाग्यशालिने अष्टदशा भुजपूज्या सा सहस्रपुजा सती यत्र वक्ष्यन्ते दक्षिणाद करक्रमात् अक्षमाला च कमलं पानोऽसि कुलिचं कथा चक्रं त्रिचूलं शङ्को खण्डा च पासकग शक्तिर्दण्डशर्मशां पानभद्रं कमण्डलुः अलङ्कृतपूजा रायुते कमलासनां सर्वदेवमयीमीषां महालक्ष्मीमिमां रुब पूजये सर्वलोकानां सदेवानां प्रभुर्भवे गौरीदेहासमुत्पूता या सद्वै गुणाश्रया साक्षात् सरस्वती प्रोक्ता सुम्पासुरणिबर्हिणे ततौ चाष्टभुजावानमुसले शूलचक्रभृतो शङ्कं कण्ठां लाङ्कलं च कार्मुकं वसुतादिब ये सा शम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्बमदिनि देवी सुम्पासुरणिबर्हिणे इत्युक्तानि स्वरूपाणि मूर्तीणां दवभार्तिव उपासनं जघन्मातु पृद निसामय निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयो भोज्ये पृष्ठतो मिथुनत्रयं विरञ्चीश्वरया मध्ये रुत्रो गौर्या च दक्षिणे वामे लक्ष्म्याकृषिकेशः पुरतो देवताद्रयम् अष्टादशभुजा मध्ये वामे चास्यातसानना दक्षिणे अष्टभुजा लक्ष्मेर्महती समर्चयेत् अष्टदशभुजा चैषा यथा भोज्या नरादिव दशानना अष्टभुजा दक्षिणोदरयोस्तथा कालमृत्यु च सम्भुज्यौ सर्वारिष्टप्रशान्तये यदा साष्टपुजापूज्या सुम्पासुरनिबर्हिणे नवाश्यासक्तयः पूज्यास्तदाुद्रविनायकौ नमो देव्या युधि स्तोत्रैर्महालक्ष्मीसमर्चयेत् अवतारत्रयाच्याम् स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजासैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली शैवप्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजये जगदन्तात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिप्रलङ्कारैः कन्दपुष्पैस्तदाक्षदैः धूबैः दीवक्षनैवेद्यैः ना ना नानापक्षमन्वितैः ऋतिराग्धेन बलिना मांशेन सुरयानृवा प्राणामाचमनीयेन चन्तनेन सुगन्तिना सकर्पूरै च ताम्बूलैः भक्तिभावसमन्वितैः वामभागे क्रतो देव्याच्छिन्नशीर्षं महासुरं पूजयेन्महिषं येन प्राप्तं सायुज्य दक्षिणे पुरदर्शिंहं समग्रं धर्ममेश्वरं वाहनं पूज्ये देव्या येन चराचरं स्तवनं गुर्याच्चस्तवनं दीमांसस्या एकाक्रमानसग तदा कृताञ्जलिर्भूत्वा सुविरचरितैरिमैः एकेन वा मध्यमेन नैके नेतरयोरिह चरितार्थं तु न जभेजपञ्जित्रमाप्नुयात् प्रदक्षिणनमस्कारान् कृत्वा मोच्ने कृताञ्जलिः क्षमापये जगत्तात्रीं मुहुर्मुहुरतन्द्रितः प्रदिश्लोकं च जुहूयात् पायसं दिलसर्पिषा जुहूयास्तोत्रमन्ध्रैर्वा चण्डिकायै शुभं हवीः भूयो नाम पदे देवी पूजये सुषमाहितः प्रयद प्राञ्जलि प्रह्व प्रणम्या रोव्यचात्मनि सुशिरं वावयेदीसां चण्डिकां दन्मयो भवेतु एवं य पूजयेद्भक्त्यां प्रत्यहं परमेश्वरीं भुक्त्वा भोकान् यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयेदे नित्यं चण्डिकां भक्तवर्षलां भस्मीकृत्यास्य पुण्यानि निर्दखित् परमेश्वरी पूजय भूपाल सर्वलोकमहेश्वरीं त्यक्तोन विधानेन चण्डिकां सुखमाप्स्यसि इति वैकृतं रहस्यं सम्पूर्णम्